ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। आज आप दिव्य अर्जुन कृत सूर्य स्तवनम स्त्रोत श्रवण करने वाले हैं। भगवान सूर्य का यह स्त्रोत जो व्यक्ति पाठन करता है, श्रवण करता है, उसकी समस्त प्रकार की ग्रह बाधाएं शांत हो जाती हैं। भगवान सूर्य ग्रहों के राजा माने जाते हैं और भगवान सूर्य के इस स्त्रोत के पाठ करने से समस्त प्रकार की ग्रह बाधा शांत तो होती ही है, क्योंकि भगवान सूर्य की जब कृपा हो जाए तो बाकी ग्रहों को अपने आप ही कृपा करनी ही पड़ती है। यह स्त्रोत समस्त प्रकार की नकारात्मक ऊर्जाओं को दूर करता है, दरिद्रता का नाश करता है, रोग, कष्ट, संकट, विघ्न विपत्तियों को दूर करता है और शत्रुओं के ऊपर विजय की प्राप्ति होती है। चलिए श्रवण करते हैं दिव्य अर्जुन कृत सूर्य स्तवनम स्त्रोत और भगवान सूर्य की कृपा प्राप्त करते हैं। अर्जुन कृत सूर्य स्तवनम जयति किरणमाली भासुरः सप्त सप्तिः सकल भुवन धामा प्राप्तिगन्ताट्टहासः भवति विगत पापं कीर्तनादेव यस्य प्रचुर कलुष दोषैर्ग्रस्तमङ्गं नराणाम् उद्यन्तमम्बरतले सुरसिद्ध सङ्घाः स ब्रह्म दैत्य मुनि किन्नर नाग यक्षाः त्वामर्चयन्ति विबुधा प्रणतैः शिरोभिश्चञ्चत्किरीटमणिमाभिरनुत्तमाभिः उत्साह शक्तिमय शौर्य समन्वितानां सेवा प्रयोग रचना विधि तत्पराणां कार्याणि यन्न फलदानि भवन्ति पुंसां हेतुस्त्वभक्तिर्हनाथ तवेति नूनं तेजो राशिस्त्वमिह शरणं सर्वतो दुःखितानां त्वत्तल्योऽन्यो जगति सकले नास्ति कच्चित् दयालुः त्वय्येकस्मिन् भवति सकला भक्तिरन्विष्यमाणा त्वामासाद्य प्रभवति कुतो व्याधि दुःखं नराणां का कुष्ठाभिहता क्वचारिभिरथो को व्याधिभिः पीडितः के खड्गबन्धजडा कः शीर्णचरणः को वा विपन्नकृणः इत्येवं प्रशमीक्ष देव कृपया दोषात् परित्रायसे कस्यान्यस्य परोपकार निरता चेष्टा यथैषा तव उदधि जलतरङ्गा क्षोभलोलाक्षि युगमयैः फणिमणिमयूखोद्भासि तैर्लेलिहद्भिः प्रणिपतित शिरोभिर्नागमुख्यैरजस्त्रं श्रुतिभिरनुपमाभिः स्तूयसे पुष्कलाभिः तव सुरवर गच्छतु नुसरन्ति त्रिदशनदीकमलोद्गता निवालैः कनक कमलरेणु पिञ्जितानि भ्रमरकुलानि पतङ्ग चापराणि त्वं विष्णुस्त्वं शशाङ्कस्त्वामसुरमन्थनः षण्मुखस्त्वं धनेश त्वं कालस्त्वं च धाता क्षितिधरमलया आश्रयस्त्वं हुतासः ॐ कारस्त्वं दुजानां त्वमिह जलधिनिधिस्त्वं सरस्त्वं च रुद्र त्वं मुख्यस्त्वं पयोदो व्रतमनियमास्त्वं जगत्सर्वमेव। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। अर्जुन कृत शूरस्तवनं जयति किरणमाली भासुरः सप्त सप्तिः सकल भुवन धामा प्राप्तिगन्ताट्टहासः भवति विगत पापं कीर्तनादेव यस्य प्रचुर कलुष दोषैर्ग्रस्तमङ्गं नराणाम् उद्यन्तमम्बरतले सुरसिद्ध सङ्घाः स ब्रह्म दैत्य मुनि किन्नर नाग यक्षाः त्वामर्चयन्ति विबुधा प्रणतैः शिरोभिश्चञ्चत्किरीटमणिमाभिरनुत्तमाभिः उत्साह शक्तिमय शौर्य समन्वितानां सेवा प्रयोग रचना विधि तत्पराणां कार्याणि यन्न फलदानि भवन्ति पुंसां हेतुस्त्वभक्तिर्हनाथ तवेति नूनं तेजो राशिस्त्वमिह शरणं सर्वतो दुःखितानां त्वत्तल्योऽन्यो जगति सकले नास्ति कच्चित् दयालुः त्वय्येकस्मिन् भवति। भवति सकला भक्तिरन्विष्यमाणा त्वामासाद्य प्रभवति कुतो व्याधिदुःखं नराणां। का कुष्ठाभिहता क्वचारिभिरथो को व्याधिभिः पीडितः के खड्गबन्धजडा कः शीर्णचरणः को वा विपन्नकृणः इत्येवं प्रशमीक्ष्य देव कृपया दोषात् परित्रायसे कस्यान्यस्य परोपकार निरता चेष्टा यथैषा तव उदधि जलतरङ्ग क्षोभलोलाक्षियुगमैः फणिमणिमयूखोद्भासि तैर्लेलिहद्भिः प्रणिपतितशिरोभिर्नागमुख्यैरजस्त्रं श्रुतिभिरनुपमाभिः स्तूयसे पुष्कलाभिः तव सुरवर गच्छतु नुसरन्ति त्रिदशनदीकमलोद्गता निबालै कनककमलरेणु पिञ्जितानि भ्रमरकुलानि पतङ्ग चापराणि त्वं विष्णुस्त्वं शशाङ्कस्त्वामसुरमन्थनः षण्मुखस्त्वं धनेशस्त्वं कालस्त्वं च धाता क्षितिधरमलया आश्रयस्त्वं हुतासः। ॐ कारस्त्वं दुजानां त्वमिह जलधिनिधिस्त्वं सरस्त्वं च रुद्रस्त्वं मुख्यस्त्वं पयोदो व्रतमनियमास्त्वं जगत्सर्वमेव। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। अर्जुन कृतशूरस्तवनं जयति किरणमाली भासुरः सप्तसप्तिः सकलभुवन धामा प्राप्तिगन्ताट्टहासः भवति विगत पापं कीर्तनादेव यस्य प्रचुर कलुषदोषैर्ग्रस्तमङ्गं नराणाम् उद्यन्तमम्बरतले सुरसिद्धसङ्घाः स ब्रह्मदैत्यमुनिकिन्नरनागयक्षाः त्वामर्चयन्ति विबुधा प्रणतैः शिरोभिश्चञ्चत्किरीटमणिमाभिरनुत्तमाभिः उत्साह शक्तिमय शौर्यसमन्वितानां सेवा प्रयोगरचना विधि तत्पराणां कार्याणि यन्न फलदानि भवन्ति पुंसां हेतुस्त्वभक्तिरिह नाथ तवेति नूनं तेजोराशिस्त्वमिह शरणं सर्वतो दुःखितानां त्वत्तल्योऽन्यो जगति सकले नास्ति कच्चित् दयालुः त्वय्येकस्मिन् भवति सकला भक्तिरन्विष्यमाणा त्वामासाद्य प्रभवति कुतो व्याधिदुःखं नराणां। का कुष्ठाभिहता क्वचारिभिरथो को व्याधिभिः पीडितः के खड्गबन्धजडा कः शीर्णचरणः को वा विपन्नकृणः इत्येवं प्रशमीक्ष्य देव कृपया दोषात् परित्रायसे कस्यान्यस्य परोपकार निरता चेष्टा यथैषा तव उदधि जलतरङ्ग क्षोभलोलाक्षियुगमैः फणिमणिमयूखोद्भासि तैर्लेलिहद्भिः प्रणिपतितशिरोभिर्नागमुख्यैरजस्त्रं श्रुतिभिरनुपमाभिः स्तूयसे पुष्कलाभिः तव सुरवर गच्छतु नुसरन्ति त्रिदशनदीकमलोद्गता निबालै कनककमलरेणु पिञ्जितानि भ्रमरकुलानि पतङ्ग चापराणि त्वं विष्णुस्त्वं शशाङ्कस्त्वामसुरमन्थनः षण्मुखस्त्वं धनेशस्त्वं कालस्त्वं च धाता क्षितिधरमलया आश्रयस्त्वं हुतासः। ॐ कारस्त्वं दुजानां त्वमिह जलधिनिधिस्त्वं सरस्त्वं च रुद्रस्त्वं मुख्यस्त्वं पयोदो व्रतमनियमास्त्वं जगत्सर्वमेव। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। अर्जुन कृतशूरस्तवनं जयति किरणमाली भासुरः सप्तसप्तिः सकलभुवन धामा प्राप्तिगन्ताट्टहासः भवति विगत पापं कीर्तनादेव यस्य प्रचुर कलुषदोषैर्ग्रस्तमङ्गं नराणाम् उद्यन्तमम्बरतले सुरसिद्धसङ्घाः। सिद्धसङ्घाः सब्रह्मदैत्यमुनिकिन्नरनागयक्षाः त्वामर्चयन्ति विबुधा प्रणतैः शिरोभिश्चञ्चत्किरीटमणिमाभिरनुत्तमाभिः उत्साह शक्तिमय शौर्यसमन्वितानां सेवा प्रयोगरचना विधि तत्पराणां कार्याणि यन्न फलदानि भवन्ति पुंसां हेतुस्त्वभक्तिरिह नाथ तवेति नूनं तेजोराशिस्त्वमिह शरणं सर्वतो दुःखितानां त्वत्तल्योऽन्यो जगति सकले नास्ति कच्चित् दयालुः त्वय्येकस्मिन् भवति सकला भक्तिरन्विष्यमाणा त्वामासाद्य प्रभवति कुतो व्याधिदुःखं नराणां कः कुष्ठाभिहता क्वचारिभिरथो को व्याधिभिः पीडितः के खड्गबन्धजडा कः शीर्णचरणः को वा विपन्नकृणः इत्येवं प्रशमीक्ष देव कृपया दोषात् परित्रायसे कस्यान्यस्य परोपकारनिरता चेष्टा यथैषा तव उदधि जलतरङ्ग क्षोभलोलाक्षियुगमैः फणिमणिमयूखोद्भासितैर्लेलिहद्भिः प्रणिपतितशिरोभिर्नागमुख्यैरजस्त्रं श्रुतिभिरनुपमाभिः स्तूयसे पुष्कलाभिः तव सुरवर गच्छतु नुसरन्ति त्रिदशनदीकमलोद्गता निबालैः कनककमलरेणु पिञ्जितानि भ्रमरकुलानि पतङ्गचापराणि त्वं विष्णुस्त्वं शशाङ्कस्त्वामसुरमन्थनः षण्मुखस्त्वं धनेशस्त्वं कालस्त्वं च धाता क्षितिधरमलया आश्रयस्त्वं हुतासः ॐ कारस्त्वं दुजानां त्वमिह जलधिनिधिस्त्वं सरस्त्वं च रुद्र त्वं मुख्यस्त्वं पयोदो व्रतमनियमास्त्वं जगत्सर्वमेव। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। अर्जुनकृतशूरस्तवनं जयति किरणमाली भासुरः सप्तसप्तिः सकलभुवनधामा प्राप्तिगन्ताट्टहासः भवति विगतपापं कीर्तनादेव यस्य प्रचुरकलुषदोषैर्ग्रस्तमङ्गं नराणाम् उद्यन्तमम्बरतले सुरसिद्धसङ्घाः सब्रह्मदैत्यमुनिकिन्नरनागयक्षाः त्वामर्चयन्ति विबुधा प्रणतैः शिरोभिश्चञ्चत्किरीटमणिमाभिरनुत्तमाभिः उत्साह शक्तिमय शौर्यसमन्वितानां सेवा प्रयोगरचना विधि तत्पराणां कार्याणि यन्न फलदानि भवन्ति पुंसां हेतुस्त्वभक्तिरिह नाथ तवेति नूनं तेजोराशिस्त्वमिह शरणं सर्वतो दुःखितानां त्वत्तल्योऽन्यो जगति सकले नास्ति कच्चित् दयालुः त्वय्येकस्मिन् भवति सकला भक्तिरन्विष्यमाणा त्वामासाद्य प्रभवति कुतो व्याधिदुःखं नराणां कः कुष्ठाभिहता क्वचारिभिरथो को व्याधिभिः पीडितः के खड्गबन्धजडा कः शीर्णचरणः को वा विपन्नकृणः इत्येवं प्रशमीक्ष देव कृपया दोषात् परित्रायसे कस्यान्यस्य परोपकारनिरता चेष्टा यथैषा तव उदधि जलतरङ्ग क्षोभलोलाक्षियुगमैः फणिमणिमयूखोद्भासितैर्लेलिहद्भिः प्रणिपतितशिरोभिर्नागमुख्यैरजस्त्रं श्रुतिभिरनुपमाभिः स्तूयसे पुष्कलाभिः तव सुरवर गच्छतु नुसरन्ति त्रिदशनदीकमलोद्गता निबालैः कनककमलरेणु पिञ्जितानि भ्रमरकुलानि पतङ्गचापराणि। रुद्राणी त्वं विष्णुस्त्वं शशाङ्कस्त्वामसुरमन्थनः षण्मुखस्त्वं धनेश त्वं कालस्त्वं च धाता क्षितिधरमलया वाश्रयस्त्वं हुतासः। ॐ कारस्त्वं दुजानां त्वमिह जलधिनिधिस्त्वं सरस्त्वं च रुद्र त्वं मुख्यस्त्वं पयोदो व्रतमनियमास्त्वं जगत्सर्वमेव। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। अर्जुन कृतशूरस्तवनं जयति किरणमाली भासुरः सप्तसप्तिः सकलभुवनधामा प्राब्धिगन्ताट्टहासः भवति विगत पापं कीर्तनादेव यस्य प्रचुरकलुषदोषैर्ग्रस्तमङ्गं नराणाम् उद्यन्तमम्बरतले सुरसिद्धसङ्घाः स ब्रह्मदैत्यमुनिकिन्नरनागयक्षाः त्वामर्चयन्ति विबुधा प्रणतैः शिरोभिश्चञ्चत्किरीटमणिमाभिरनुत्तमाभिः उत्साह शक्तिमय शौर्यसमन्वितानां सेवा प्रयोगरचना विधि तत्पराणां कार्याणि यन्न फलदानि भवन्ति पुंसां हेतुस्त्वभक्तिरिह नाथ तवेति नूनं तेजोराशिस्त्वमिह शरणं सर्वतो दुःखितानां त्वत्तल्योऽन्यो जगति सकले नास्ति कच्चित् दयालुः त्वय्येकस्मिन् भवति सकला भक्तिरन्विष्यमाणा त्वामासाद्य प्रभवति कुतो व्याधिदुःखं नराणां का कुष्ठाभिहता क्वचारिभिरथो को व्याधिभिः पीडितः के खड्गबन्धजडा कः शीर्णचरणः को वा विपन्नकृणः इत्येवं प्रशमीक्ष्य देव कृपया दोषात् परित्रायसे कस्यान्यस्य परोपकारनिरता चेष्टा यथैषा तव उदधिजलतरङ्ग क्षोभलोलाक्षियुगमैः फणिमणिमयूखोद्भासितैर्लेलिहद्भिः प्रणिपतितशिरोभिर्नागमुख्यैरजस्त्रं श्रुतिभिरनुपमाभिः स्तूयसे पुष्कलाभिः तव सुरवर गच्छतु नुसरन्ति त्रिदशनदीकमलोद्गता निवालैः कनककमलरेणु पिञ्जितानि भ्रमरकुलानि पतङ्गचापराणि त्वं विष्णुस्त्वं शशाङ्कस्त्वामसुरमन्थनः षण्मुखस्त्वं धनेश त्वं कालस्त्वं च धाता क्षितिधरमलया वाश्रयस्त्वं हुतासः। ॐ कारस्त्वं दुजानां त्वमिह जलधिनिधिस्त्वं सरस्त्वं च रुद्र त्वं मुख्यस्त्वं पयोदो व्रतमनियमास्त्वं जगत्सर्वमेव। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। अर्जुन कृतशूरस्तवनं जयति किरणमाली भासुरः सप्तसप्तिः सकलभुवनधामा प्राब्धिगन्ताट्टहासः भवति विगत पापं कीर्तनादेव यस्य प्रचुरकलुषदोषैर्ग्रस्तमङ्गं नराणाम् उद्यन्तमम्बरतले सुरसिद्धसङ्घाः स ब्रह्मदैत्यमुनिकिन्नरनागयक्षाः त्वामर्चयन्ति विबुधा प्रणतैः शिरोभिश्चञ्चत्किरीटमणिमाभिरनुत्तमाभिः उत्साह शक्तिमय शौर्यसमन्वितानां सेवा प्रयोगरचना विधि तत्पराणां कार्याणि यन्न फलदानि भवन्ति पुंसां हेतुस्त्वभक्तिरिह नाथ तवेति नूनं तेजोराशिस्त्वमिह शरणं सर्वतो दुःखितानां त्वत्तल्योऽन्यो जगति सकले नास्ति कच्चित् दयालुः त्वय्येकस्मिन् भवति। प्रभवति सकला भक्तिरन्विष्यमाणा त्वामासाद्य प्रभवति कुतो व्याधि दुःखं नराणां। का कुष्ठाभिहता क्वचारिभिरथो को व्याधिभिः पीडितः के खड्गबन्धजडा कः शीर्णचरणः को वा विपन्नकृणः। इत्येवं प्रशमीक्ष्य देव कृपया दोषात् परित्रायसे कस्यान्यस्य परोपकार निरता चेष्टा यथैषा तव उदधि जलतरङ्ग क्षोभलोलाक्षियुगमैः फणिमणिमयूखोद्भासितैर्लेलिहद्भिः प्रणिपतितशिरोभिर्नागमुख्यैरजस्त्रं श्रुतिभिरनुपमाभिः स्तूयसे पुष्कलाभिः तव सुरवर गच्छतु नुसरन्ति त्रिदशनदीकमलोद्गता निबालैः कनककमलरेणु पिञ्जितानि भ्रमरकुलानि पतङ्गचापराणि। त्वं विष्णुस्त्वं शशाङ्कस्त्वामसुरमन्थनः षण्मुखस्त्वं धनेशस्त्वं कालस्त्वं च धाता क्षितिधरमलया आश्रयस्त्वं हुतासः। ॐ कारस्त्वं दुजानां त्वमिह जलधिनिधिस्त्वं सरस्त्वं च रुद्र त्वं मुख्यस्त्वं पयोदो व्रतमनियमास्त्वं जगत्सर्वमेव। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। अर्जुन कृतशूरस्तवनं जयति किरणमाली भासुरः सप्तसप्तिः सकलभुवन धामा प्राप्तिगन्ताट्टहासः भवति विगत पापं कीर्तनादेव यस्य प्रचुरकलुषदोषैर्ग्रस्तमङ्गं नराणाम् उद्यन्तमम्बरतले सुरसिद्धसङ्घाः स ब्रह्मदैत्यमुनिकिन्नरनागयक्षाः त्वामर्चयन्ति विबुधा प्रणतैः शिरोभिश्चञ्चत्किरीटमणिमाभिरनुत्तमाभिः उत्साह शक्तिमय शौर्यसमन्वितानां सेवा प्रयोगरचना विधि तत्पराणां कार्याणि यन्न फलदानि भवन्ति पुंसां हेतुस्त्वभक्तिरिह नाथ तवेति नूनं तेजोराशिस्त्वमिह शरणं सर्वतो दुःखितानां त्वत्तल्योऽन्यो जगति सकले नास्ति कच्चित् दयालुः त्वय्येकस्मिन् भवति सकला भक्तिरन्विष्यमाणा त्वामासाद्य प्रभवति कुतो व्याधि दुःखं नराणां। का कुष्ठाभिहता क्वचारिभिरथो को व्याधिभिः पीडितः के खड्गबन्धजडा कः शीर्णचरणः को वा विपन्नकृणः। इत्येवं प्रशमीक्ष्य देव कृपया दोषात् परित्रायसे कस्यान्यस्य परोपकार निरता चेष्टा यथैषा तव उदधि जलतरङ्ग क्षोभलोलाक्षियुगमैः फणिमणिमयूखोद्भासितैर्लेलिहद्भिः प्रणिपतितशिरोभिर्नागमुख्यैरजस्त्रं श्रुतिभिरनुपमाभिः स्तूयसे पुष्कलाभिः तव सुरवर गच्छतु नुसरन्ति त्रिदशनदीकमलोद्गता निबालैः कनककमलरेणु पिञ्जितानि भ्रमरकुलानि पतङ्गचापराणि। त्वं विष्णुस्त्वं शशाङ्कस्त्वामसुरमन्थनः षण्मुखस्त्वं धनेशस्त्वं कालस्त्वं च धाता क्षितिधरमलया आश्रयस्त्वं हुतासः। ॐ कारस्त्वं दुजानां त्वमिह जलधिनिधिस्त्वं सरस्त्वं च रुद्र त्वं मुख्यस्त्वं पयोदो व्रतमनियमास्त्वं जगत्सर्वमेव। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। अर्जुन कृतशूरस्तवनं जयति किरणमाली भासुरः सप्तसप्तिः सकलभुवन धामा प्राप्तिगन्ताट्टहासः भवति विगत पापं कीर्तनादेव यस्य प्रचुरकलुषदोषैर्ग्रस्तमङ्गं। दोषैर्ग्रस्तमङ्गं नराणाम् उद्यन्तमम्बरतले सुरसिद्धसङ्घाः स ब्रह्मदैत्यमुनिकिन्नरनागयक्षाः त्वामर्चयन्ति विबुधा प्रणतैः शिरोभिश्चञ्चत्किरीटमणिमाभिरनुत्तमाभिः उत्साह शक्तिमय शौर्यसमन्वितानां सेवा प्रयोगरचना विधि तत्पराणां कार्याणि यन्न फलदानि भवन्ति पुंसां हेतुस्त्वभक्तिरिह नाथ तवेति नूनं तेजोराशिस्त्वमिह शरणं सर्वतो दुःखितानां त्वत्तल्योऽन्यो जगति सकले नास्ति कच्चित् दयालुः त्वय्येकस्मिन् भवति सकला भक्तिरन्विष्यमाणा त्वामासाद्य प्रभवति कुतो व्याधिदुःखं नराणां का कुष्ठाभिहता क्वचारिभिरथो को व्याधिभिः पीडितः के खड्गबन्धजडा कः शीर्णचरणः को वा विपन्नकृणः इत्येवं प्रशमीक्ष्य देव कृपया दोषात् परित्रायसे कस्यान्यस्य परोपकारनिरता चेष्टा यथैषा तव उदधि जलतरङ्ग क्षोभलोलाक्षियुगमैः फणिमणिमयूखोद्भासि तैर्लेलिहद्भिः प्रणिपतितशिरोभिर्नागमुख्यैरजस्त्रं श्रुतिभिरनुपमाभिः स्तूयसे पुष्कलाभिः तव सुरवर गच्छतु नुसरन्ति त्रिदशनदीकमलोद्गतानि बालैः कनककमलरेणु पिञ्जितानि भ्रमरकुलानि पतङ्गचापराणि त्वं विष्णुस्त्वं शशाङ्कस्त्वामसुरमन्थनः षण्मुखस्त्वं धनेशस्त्वं कालस्त्वं च धाता क्षितिधरमलया आश्रयस्त्वं हुतासः ॐ कारस्त्वं दुजानां त्वमिह जलधिनिधिस्त्वं सरस्त्वं च रुद्र त्वं मुख्यस्त्वं पयोदो व्रतमनियमास्त्वं जगत्सर्वमेव। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रौं सः सूर्याय नमः।